আজ্ঞা জয় জগন্নাথ। हरी बोलो, हरी हरी बोलो, हरी हरी बोलो। हरी बोलो, हरी हरी बोलो, हरी हरी बोलो। ओम श्री परमात्मने नमः। अथो पंचदशोऽध्यायः श्री पुरुषोत्तमयोग। श्री भगवानुवाच ऊर्ध्वमूलमधःशाखमस्मत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुणा प्रवरधा विषयप्रवालः अधश्च मूलानि निसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्तेह तथोपलभ्यते नान्तो न चरति न च सम्प्रतिष्ठा अस्मत्थमेनं सुविरोढमूल असङ्गशस्त्रेण गुणेन चित्वा तथा पदं तत्परिमागिताभ्यं यस्मिन् गतानो जीवलोके हरी बोलो, हरी हरी बोलो, हरी हरी बोलो। जगदभासयते खिला गच्छन्दामसि गच्छाग्नो तत्तेजो विद्धिमामग गामा विश्वजभूतानि धारयामहमोजसा उष्णामि चौषधि सर्वा सोमवत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणः पानस्समायुक्तः पदमन्यं चतुर्विधं सर्वश्चिताहं हृदि सन्निविष्टो पदस्मदिज्ञानपदोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविवेद च अहं विभूतानि इतश्चोच्यते उत्तमः पुरुषस्तन्या परमात्मेऽद्भ्रावृतः यो लोकोत्रयमाविश्य विभक्तमय ईश्वरः यस्मात् धर्मतीतोः मक्षरादपि चोत्तमः अतस्मै लोकवेदै च प्रथिता पुरुषोत्तमं यो मामेवावसम्मूढो जानाति पुरुषोत्तमं स सर्वमहति मामे एतदमुच्चावद्भिमान् स्यात् कृतकृतेयां स्वस्तिना इन्द्रो वृद्धश्रवाः शान्तिरापः शान्तिरोषधयः शान्तिरेव मनसपतयः शान्तिर्विश्व